श्रीराम जागृहि श्रीराम जा श्री प्रभातकाले प्राची उन्मीलिता स्थिता गृहीत्वा पायसकलशं कौसल् गृहेऽस्मिन् ऋषिवर्याणां सामगीतगायनम् गीतगायनम् गोशालासु वत्सातृप्ता पीत्वा वै पायसं मन्दिरप्राप्ता बन्दिनो गता गीत्वा पायसकलशं कौसल्यामाौली कौसल्यामाौली जागृहि राम गते दिने तु सुमंत्रद्वारा दर्पणशशि दर्शनम् अद्य राघवकुरुतादृशं दर्पणरविदर्शनम् वसिष्ठवर्यैः पूजापात्रं नीतं जागृहि प्राची प्राचीनुन्मीलिता स्थिता गृहीत्वा पायसकलशं कौसल्या माली कौसल्या गृहिष्णीरा